महातन्द्री महादन्तिवक्त्रापि पञ्चास्य मान्याः विजीन्द्रादिमृग्या गणेशाभिगामी विदत्तां श्रियं कापि कल्याणमूर्तिः शारदाम्भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिं क्रियात् चतुर्भिस्फटिकमणिमयीं अक्षमालां ददाना हस्तेनैकेन पद्मं सितमपि च शुकं पुस्तकं च परेण भासाकुन्देन्दुशङ्खस्फटिकमणिनिभा भासमाना समाना सा मे वाग्देवतेयन्निवसतु वदने सर्वदा सुप्रसन्ना गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां नारायणं पद्मभुवं वसिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं शुकं गौडपदं महान्तं गोविन्दयोगीन्द्रमतास्य शिष्यं श्रीशङ्कराचार्यमतास्य पद्मपादस्य हस्तामलकं च शिष्यं तं तोटकं वार्तिककारमन्यान् अस्मद्गुरून् सन्ततमानतोऽस्मि। दत्तात्रेय हरे कृष्ण उन्मत्तानन्ददायक दिगम्बरमुने बालपिशाचज्ञानसागर यदीयाङ्घ्रिचिन्ता सुपूता च वाणी यदीयं स्वरूपं सदा ध्यानयोग्यं तमेवेन्दुचूडाख्यदिव्यावतारं मनोवाक्शरीरैः गुरुश्रेष्ठमीडे अज्ञानान्तर्गहनपतितान् आत्मविद्योपदेशैः त्रातुं लोकान् भवतवशिका तापपापश्यमानान् मुक्त्वा मौनं वटविटपिनो मूलतो निष्पदन्ति शम्भोर्मूर्तिः चरति भुवने शङ्कराचार्यरूपाः शास्त्रं शारीरमीमांसा देवस्य परमेश्वरः आचार्याः शङ्कराचार्याः सन्तु मे जन्मजन्मनि। श्रीहरये नमः। श्रीहस्पतिया भगवान्